स्येवोत्कः सौवरी नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले ताक्षं साक्षात् अक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुदं त्रक्षसूनुम् मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत् त्वं भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालिः श्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदां भोजभाजा पक्षक्षिप्तः तद्दुरापं पयोगात् घोरे तस्मिन् सूरजा निरवासे तीरे वृक्षाः विक्षताः श्वेलवेगात् पक्षिव्राताः पेतुरब्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातं काले तस्मिन् एकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धाम ग्रीष्म भीष्मोष्म तप्ता गोगोपालाः व्यापिबन् क्ष्वेलतोऽयं नश्यज्जीवान् विच्युतान् श्मातले तान् विश्वान् पश्यन्नच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासित द्राक् पीयूषाम्

गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दाः त्वां च दृष्ट्वा पुरस्तात् द्रागावौरुः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निना आदाः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्तः काचिदानन्दमूर्छाः आश्चर्योऽयं श्वेलवेगो मुकुन्द इत्युक्तो गोपैः नन्दितो वन्दितो भूः एवं भक्तान्मुक्तजीवानपि त्वं मुग्धापाङ्गैः हस्तरोगांस्तनोषि तादृग्भूतस्पीतकारुण्यभूमा रोगात्पायाः वायुगेहादिनाथ नारायण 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 श्रीकृष्णार्पणमस्तु